ओम श्रीकृष्ण परब्रह्मणे नमः। श्रीगीतामाहात्म्यं दरो उवाच भगवन् परमेशाना भक्तिरिव विचारिणी प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभो। श्रीविष्णुरुवाच प्रारब्धं भुज्यमानोऽपि गीताभ्यासरतः सदा सा मुक्तः सा सुखी लोके कर्मणा नोपलिप्यते। महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलमम्बसा। गीतायाः पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै। सर्वे देवाश्च ऋषयो योगिनः पन्नगाश्च ये गोपाला गोपिका वापि नारदोद्धवपार्षदैः सहायो जायते शीघ्रं यत्र गीता प्रवर्तते। यत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि। गीताश्रयेऽहं तिष्ठामि गीतामेचोत्तमं गृहं। गीताज्ञानमुपाश्रित्य त्रीन् लोकान् पालयाम्यहं। गीता मे परमा विद्या ब्रह्मरूपा न संशयः। अर्धमात्राक्षरा नित्या स्वानिर्वाच्य पदात्मिका। चिदानन्देन कृष्णेन प्रोक्त्वा सुमुक्तोऽर्जुनं वेदत्रयी परानन्दा तत्त्वार्थज्ञानमम्बस। योष्टादशा जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं न सा लभते ततो याति परं पदं। पाठे समर्थसम्पूर्णे तदर्थं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः। त्रिभागं पठमानस्तु गङ्गास्नानं फलं लभेत्। षडंसं जपमानस्तु सोमयागं फलं लभेत्। एकाध्यायं तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकम् अवाप्नोति गणो भूत्वा वसेच्छिरम्। अध्यायश्लोकपादं वा नित्यं यः पठते नरः सा याति नरतां यावन्मनुकालं वसुन्धरे। गीतायाः श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीणेकं तदर्थं वा श्लोकानां यः पठेन्नरः चन्द्रलोकामवाप्नोति वर्षाणामैतं ध्रुवं। गीतापाठसमायुक्तो मृतो मानुषतां व्रजेत्। गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम्। गीतेत् उच्चारसंयुक्तो म्रियमाणो गतिं लभेत्। गीतार्थश्रवणाशक्तो महापापो युतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः सा विज्ञेयो देहान्ते परमं पदं। गीतामाश्रित्य बहवो भूभुजो जनकादयः निर्धूता कल्मषा लोके गीता याताः परं पदम्। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य श्रम एवाशुदाहृतः। एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः सा तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। सूत उवाच माहात्म्यमेतद् गीताया मया प्रोक्तं सनातनं। गीतां ते च पठद्यस्तु यदुक्तं तत्फलं लभेत् इति श्रीवराहपुराणे गीतामाहात्म्यं सम्पूर्णम्। ओम श्रीकृष्ण परब्रह्मणे नमः।